ॐ हिरण्यवर्णां हरिणीं सुवर्णरसदश्रजाम् चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मघावग, तां मघावघजातवेदो लक्ष्मीमनपकामिनी यस्यां हिरण्यं विन्दे यङ्गावश्वं पुरुषानघम् अश्वपूर्वां रथमध्याम् अस्ति नादप्रबोधिनीं श्रियं देवेमुपद्भगे श्रीर्मा देवी जुषताम् कां सोऽस्मिताम् हिरण्यप्राकाराम् मार्द्राम् ज्वलन्तीम् दृप्ताम् दर्पयन्तीम् पद्मे स्थिताम् पद्मवर्णान्तामि होग श्रियम् चंद्रा प्रभासा यशा ज्वल शि लोके दुष्टा मुधरा पद्मीमी शरणमघं प्रबद्ये लक्ष्मे नश्यता आदित्यवर्णे तपसोति जातो वनस्पतिस्तव वृक्षो च बिळ्वः तस्य पलानिदपसाधु नन्दु मायान्तरायाश्च भाग्या अलक्ष्मीः उपैतु मां देवसगकीर्तिश्च मणिनासः प्रादुर्भूतोऽस्मिरास्तेष्ं कीर्तिवृष्टिं ददातु मे क्षुप्पिपासामलाम् ज्येष्ठामलक्ष्मीर्नाशयाम् यथम् अभूतिमसमृद्धिम् च सर्वाम् निर्नुद गृगाथ गन्धद्वारा दुरादर्शाम् नित्यपुष्टां गरीषिणी ईश्वरी गुं सर्वभूतानां तामिहोगप्लवे श्रियम् मनस काममकूतिम्भाचः सत्यमशी मही पशूनाम् रूपमन्यस्य महि श्रियशताम् यशः कर्दमे न भूता मयि सम्भव कर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनी आपसृजन्तु स्निग्धादिचिक्ली तव स गृहे निच देवी मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदोमघावद आर्द्रां यकरिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो मघावद मगावगजात लक्ष्मी मनपकामिनी यस्यां हिरण्यं ब्रबूदं गावो दास्योऽश्वान् विन्देयम्बुरुषानघम् ॐ महालक्ष्मीश विद्महे विष्णुपत्नीश धीमहि तन्नो लक्ष्मी प्रचोदयात् निः शान्ति शान्तिः हरिः ॐ दत्सध